दशवर्षाणि यावत् समय अग्रे सरति पौत्रः क्रमेण वर्धमानं युवकाभवत्। अधुना सः वृक्षपितामहस्य समीपं न आगच्छति स्म। पितामहः वर्णपत्रैः पौत्रं प्रतीक्षते स्म। एकस्मिन् दिने पौत्र, अहो पौत्र, आगच्छ आगच्छ पौत्र, आगच्छ सत्वरम् आगच्छ पौत्र, आगच्छ सत्वरम् आगच्छ मया सह खेलनार्थम् आगच्छ रे पौत्र, आगच्छ आगच्छ सः न आगच्छति, सः न आगच्छति। पौत्रः आगच्छति, पौत्रः आगच्छति। अहो पौत्र, आगच्छ आगच्छ पौत्र, बहुकालानन्तरम् आगतः अस्ति। आगच्छ पौत्र, आगच्छ कियत् कालं प्रतीक्षमाणः रे पौत्र, आगच्छ आगच्छ पौत्र, आगच्छ उपविश। किं त्वं मां न जानासि? न जानासि मां? पितामहः, भवतः समीपे किमस्ति? किमस्ति भवतः समीपे? किमपि नास्ति। किमर्थम् आगच्छामि अहं? किमर्थम् आगच्छामि? मां धनस्य आवश्यकता अस्ति। धनस्य कस्य? धनस्य धनं दातुं शक्नोति वा? किं त्वं धनमिच्छसि? धनं? मम समीपे धनं नास्ति रे। त्वं जानासि यत् अहं निर्धनः अस्मि। किन्तु किन्तु मम समीपे फलानि सन्ति, मधुराणि फलानि सन्ति। एतानि सर्वाणि फलानि नयतु, तान् विक्रयतु, धनमर्जयतु। निश्चयेन निश्चयेन नयामि। यः पौत्रः बाल्ये वृक्षपितामहेन सह क्रीडति स्म, वार्तालापं करोति स्म। सः द्वितीयं विचारं विना फलानि कृत्वा सत्वरं गच्छति। फलानि कृत्वा पौत्रः निर्गतः। पञ्चवर्षेभ्यः अनन्तरं पौत्रः आगच्छति, पौत्रः आगच्छति, पौत्रः आगच्छति। अहो पौत्र,
आगच्छ आगच्छ बहुकालानन्तरम् आगतः अस्ति अपि कुशली भवान् अहं पुनः युवा नास्मि अहं गृहमिच्छामि मह्यं गृहं दातुं शक्नोति वा एवं वा अस्तु मम बृहत् शाखाया छिनत्तु गृहं निर्माणं करोतु मम पौत्रः यत् प्रसन्न आसीत् प्रमुदितः अभवत् किन्तु किन्तु मया सह न सम्भाषितवान् परन्तु तस्य स्वप्नः साकारः भवेत् स्वस्तिरस्तु स्वस्तिरस्तु शाखाभिः सह गतः पौत्रः न प्रत्यागत वर्षाणि व्यतीतानि पितामहः पौत्रं प्रतीक्षते स्म 10 वर्षेभ्यः अनन्तरं